अथ पञ्चमोऽध्यायः। सूत उवाच पितर्योपरते तेन जननी ताडिता वृषम् क्व वित्तं तिष्ठति ब्रूहि हनिष्ये लत्तया न चेत् इति तद्वाक्यसन्त्रासात् जनन्या पुत्रदुःखतः कूपे पातकृतौ रात्रौ तेन सा निधनं गता। गोकर्णस्थीर्थयात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि बान्धवः। दुन्दुकारी गृहे तिष्ठत् पञ्चपण्यवधूवृतः अत्युग्रकर्मकर्ता च तत्पोषणविमूढधिः। एकदा कुलटास्तास्तु भूषणान्यविलिप्सवः तदर्थं निर्गतो गेहात् कामान्धो मृत्युमस्मरन्। यतश्च संहृत्य वित्तं वेश्म पुनर्गतः ताभ्यो यच्छत्सु वस्त्राणि भूषणानि कियन्ति च। बहुवित्तचयं दृष्ट्वा रात्रौ नार्यौ व्यचारयन् चौर्यं करोत्यसौ नित्यमतो राजा गृहीष्यति। वित्तं हृत्वा पुनश्चैनं मारयिष्यति निश्चितम् अतोऽर्थगुप्तये गूढमस्माभिः किं न हन्यते। निहत्यैनं गृहीत्वार्थं यास्यामो यत्र कुत्रचित् इति ता निश्चयं कृत्वा सुप्तं संबध्य रश्मिभिः पाशं कण्ठे निधायास्य तन्मृत्युमुपचक्रमुः। त्वरितं न ममारासौ चिन्तायुक्तास्तदा भवन्। तप्ताङ्गारसमूहांश्च तन्मुखे विचिक्षिपुः अग्निज्वालातिदुःखेन व्याकुलो निधनं गतः। तं देहं मुमुचुर्गर्ते प्रायः साहसिका स्त्रियः न ज्ञातं तद्रहस्यं तु केनापीदं तथैव च। लोकैः पृष्टा वदन्ति स्म दूरं यातप्रियो हिनः आगमिष्यति वर्षेऽस्मिन् वित्तलोभविकर्षितः। स्त्रीणां नैव तु विश्वासं दुष्टानां कारयेद्बुधः। विश्वासे यस्थितो मूढः स दुःखैः परिभूयते। सुधामयं वचो यासां कामिनां रसवर्धनं हृदयं क्षुरधाराभं प्रियः को नामयोषिताम्। संहृत्य वित्तं तायातः कुलटा बहुभर्तृकः दुन्दुकारी बभूवाथ महान् प्रेतः कुकर्मतः। वात्यारूपधरो नित्यं धावन् दशदिशोऽन्तरं शीतातपपरिक्लिष्टो निराहारः पिपासितः। न लेभे शरणं क्वापि हा दैवेति मुहुर्वदन् कियत्कालेन गोकर्णो मृतं लोकादबुध्यत। अनाथं तं विदित्वैव गया श्राद्धमचीकरात् यस्मिंस्तीर्थे तु संयाते तत्र श्राद्धमवार्तयत्।
एवं ब्रह्मन् स गोकर्णः स्वपुरं समुपेयिवान् रात्रौ गृहाङ्गणे सप्तो मागतो लक्षितपरैः तत्र सुप्तं स विज्ञाय धुन्धुकारी स्वबान्धवम् विशीते दर्शयामास महारौद्रतरं वपुः सकृन्मेषः सकृद्वस्ते सकृच्च महिषोऽभवत् सकृदिन्द्रः सकृच्छाग्निः पुनश्च पुरुषोऽभवत् वैपरीत्यमिदं दृष्ट्वा गोकर्णो धैर्यसंयुतः अयं दुर्गतिकः कोऽपि निश्चित्या ततमब्रवीत् गोकर्ण उवाच कस्त्वमुग्रतरो रात्रौ कुतो यातो दशामि मां किं वा प्रेतपिशाचो वा राक्षसोऽसीति शंसनः सूत उवाच एवं पृष्टस्तदा तेन रुरोदोच्चैः पुनः पुनः अशक्तो वचनोच्चारे संज्ञामात्रं चकारः ततोऽञ्जलौ जलं कृत्वा गोकर्णस्तमुदैरयत् तत्सेकहतपापोऽसौ प्रवक्तुमुपचक्रमे प्रेत उवाच अहं भ्राता त्वदीयोऽस्मि धुन्धुकारीति नामतः स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसकस्सोऽहं स्त्रिभिर्दुःखेन मारितः अथ प्रेतत्वमापन्नो दुर्दशां च वहाम्यहम् वाताहारेण जीवामि दैवाधीनफलोदयात् अहो बन्धो कृपासिन्धो भ्रातर्मामाशु मोचय गोकर्णो वचनं श्रुत्वा तस्मै वाक्यमथा ब्रवीत् गोकर्ण उवाच त्वदर्थं तु गयापिण्डो मया दत्तो विधानतः तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महत् गयाश्राद्धान्नमुक्तिश्चेदुपायो नापरस्त्विह किं विधेयं मया प्रेत तत्त्वं वद सविस्तरम् प्रेत उवाच गयाश्राद्धशतेनापि मुक्तिर्मे न भविष्यति उपायमपरं कञ्चित् त्वं विचारय साम्प्रतम् इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः शतश्राद्धेर्न मुक्तिश्चेदसाध्यं मोचनं तव इदानीं तो निजं स्थानमातिष्ठ प्रेतनिर्भयः तन्मुक्तिसाधकं किञ्चिदाचरिष्ये विचार्य च धुन्धुकारी निजस्थानं तेनादिष्टस्ततो गतः गोकर्णश्चिन्तयामास तां रात्रिं न तदद्यगात् प्रातस्तमागतं दृष्ट्वा लोकाप्रीत्या समागतः तत्सर्वं कथितं तेन यज्जातं च यथा निशि विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः तन्मुक्तिं नैव ते पश्यन्तः शास्त्रसञ्चयान् ततः सर्वैः सूर्यवाक्यं
तन्मुक्तौ स्थापितं परं गोकर्णस्तम्भनं चक्रे सूर्यवेगस्य वै तदा तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकम् तच्छ्रुत्वा दूरतः सूर्यः स्फुटमित्यभ्यभाषत। श्रीमद्भागवतान्मुक्तिः सप्ताहं वाचनं कुरु इति सूर्यवचः सर्वैर्धर्मरूपं तु विश्रुतं सर्वे ब्रुवन् प्रयत्नेन कर्तव्यं सुकरं त्विदम् गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः तत्र संश्रवणार्थाय देशग्रामाज्जनाययुः पङ्गुन्दवृद्धमन्दाश्च तेऽपि पापक्षयाय वै समाजस्तु महान् जातो देवविस्मयकारकः यदेवासनमास्थाय गोकर्णो कथयत्कथां सप्रेतोऽपि तदायातः स्थानं पश्यन्नितस्ततः सप्तग्रन्थियुतं तत्र पश्यत्कीचकमुच्छ्रितं तन्मूलश्छिद्रमाविश्य श्रवणार्थं स्थितो ह्यसौ वातरूपे स्थितिं कर्तुमशक्तो वंशमाविशत् वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य सः प्रथमस्कन्धतः स्पष्टमाख्यानं धेनुजोऽकरोत् दिनान्ते रक्षिता गाथा तदा चित्रं बभूवः वंशेकग्रन्थिभेदोऽबुध् सशब्दं पश्यतां सताम् द्वितीयेऽन्ये तथा सायं द्वितीयग्रन्थिभेदनं तृतीयेऽन्ये तथा सायं तृतीयग्रन्थिभेदनम् एवं सप्तदिनैश्चैव सप्तग्रन्थिविभेदनं कृत्वा स द्वादशस्कन्धश्रवणात् प्रेततां जहौ दिव्यरूपधरो जातस्तुलसीदाममण्डितः पीतवासागनश्यामो मुकुटीकुण्डलान्वितः नामभ्रातरं सद्यो गोकर्णमिति चाब्रवीत् त्वयाहं मोचितो बन्धो कृपया प्रेतकश्मलात् धन्या भागवती वार्ता प्रेतपीडा विनाशिनी सप्ताहोऽपि तथा धन्यः कृष्णलोकफलप्रदः कम्पन्ते सर्वपापानि सप्ताहश्रवणे स्थिते अस्माकं प्रलयं सद्यः कथाच्चेयं करिष्यते आर्द्रं शुष्कं लघुस्थूलं वाङ्मनः कर्म विकृतं श्रवणं विदहेत् पापं पावकः समिधो यथा अस्मिन् वै भारते वर्षे सुरेभिर्देव संसदि अकथाश्राविणां पुंसां निष्फलं जन्म कीर्तितम् किं मोहतो रक्षितेन सुपुष्टेन बलीयसा अध्रुवेण शरीरेण शुकशास्त्रकथां विना अस्थिस्तम्भं स्नायुबद्धं मांसशोणितलेपितं चर्मावनद्धं दुर्गन्धं पात्रं मूत्रपुरीशयोः जराशोकविपाकार्तं
रोगमन्दिरमातुरम् दुष्पुरं दुर्धरं दुष्टं सदोषं क्षणभङ्गुरं रुमे विड्भस्मसंज्ञान्तं शरीरमिति वर्णितम् अस्थिरेण स्थिरं कर्म कुतोऽयं साधयेन्नहि यत्प्रातः संस्कृतं चान्नं सायं तच्च विनश्यति तदीयरससम्पुष्टे काये का नाम नित्यता सप्ताहश्रवणाल्लोके प्राप्यते निकटे हरिः अतो दोषनिवृत्त्यर्थमेतदेव हि साधनम् बुद्बुदा इव तोयेषु मशका इव जन्तुषु जायन्ते मरणायैव कथा श्रवणवर्जितः जडस्य शुष्कवंशस्य यत्र ग्रन्थिविभेदनम् चित्रं किमु तदा चित्तग्रन्थिभेदकथाश्रवात् विद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयः क्षीयन्ते चास्य कर्माणि सप्ताहश्रवणे कृते संसारकर्दमालेप प्रक्षालनपटीयसे कथातीर्थे स्थिते चित्ते मुक्तिरेव बुधे स्मृता एवं ब्रुवति वै तस्मिन् विमानमागमत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरद्दीप्तिमण्डलं सर्वेषां पश्यतां भेजे विमानं दुन्दुलीसुतः विमाने वैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत् गोकर्ण उवाच अत्रैव बहवः सन्ति श्रोतारो मम निर्मलः आनीतानि विमानानि न तेषां युगपत्कुतः श्रवणं समभागेन सर्वेषामिह दृश्यते कुलभेदकुतो जातः प्रब्रुवन्तु हरिप्रियः हरिदासा ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः श्रवणं तु कृतं सर्वैर्न तथा मननं कृतं फलभेदस्ततो जातो भजनादपि मानद सप्तरात्रमुपोष्यैव प्रेतेन श्रवणं कृतं मननादि तथा तेन स्थिरचित्ते कृतं वृषम् अदृढं च हतं ज्ञानं प्रमादेन हतं श्रुतं संदिग्धो हि हतो मन्त्रो व्यग्रचित्तो हतो जपः अवैष्णवो हतो देशो हतं श्राद्धमपात्रकम् हतमश्रोत्रिये दानमनाचारं हतं कुलम् विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना मनोदोषजयश्चैव कथायां निश्चला मतिः एवमादिकृतं चेत् स्यात् तदा वै श्रवणे फलं पुनः श्रवान्ते सर्वेषां वैकुण्ठे वसतिर्ध्रुवम् गोकर्ण तव गोविन्दो गोलोकं दास्यति स्वयम् एवमुक्त्वा ययुः सर्वे वैकुण्ठं हरिकीर्तनः श्रावणे मासि गोकर्णः कथामूचे तथा पुनः सप्तरात्रवतीं भूयः श्रवणं तैः कृतं पुनः कथासमाप्तौ यज्जातं
श्रूयतां तच्च नारद। विमानैः सह भक्तैश्च हरिराविर्बभूवः। जयशब्दा नमःशब्दास्तत्रासन् बहवस्तदा। पाञ्चजन्यध्वनिं चक्रे हर्षात् तत्र स्वयं हरिः। गोकर्णं तु समालिङ्ग्याकरोत्स्वसदृशं हरिः। श्रोतॄनन्यान् घनश्यामान् पीतकौशेयवाससः। किरीटिनः कुण्डलीनस्तथा चक्रे हरिक्षणात्। तद्ग्रामे ये स्थिता जीवा आश्वचाण्डालजातयः। विमाने स्थापितास्तेऽपि गोकर्णकृपया तदा। प्रेषिता हरिलोके ते यत्र गच्छन्ति योगिनः। गोकर्णेन स गोपालो गोलोकं गोपवल्लभम्। कथाश्रवणतप्रीतो निर्ययो भक्तवत्सलः। अयोध्यावासिनः पूर्वं यथा रामेण सङ्गतः तथा कृष्णेन ते नीता गोलोकं योगिदुर्लभम्। यत्र सूर्यस्य सोमस्य सिद्धानां न गतिः कदा। तं लोकं हि गतास्ते तु श्रीमद्भागवतश्रवात्। ब्रूमोऽत्र ते किं फलवृन्दमुज्ज्वलम्। सप्ताहयज्ञेन कथासु सञ्चितम्। कर्णेन गोकर्णकथाक्षरो यै। पीतश्च ते गर्भगता न भूयः। वातामुपर्णाशनदेहशोषणैः। तपोभिरुग्रे चिरकालसञ्चितैः। योगैश्च संयान्ति न तां गतिं वै। सप्ताहगाथाश्रवणेन यान्ति याम्। इतिहासमिमं पुण्यं शाण्डिल्योऽपि मुनीश्वरः। पठते चित्रकूटस्थो ब्रह्मानन्दपरिप्लुतः। आख्यानमेतत् परमं पवित्रम्। श्रुतं सकृद्वै विदहेदगौगम्। श्राद्धे प्रयुक्तं पितृतृप्तिमावहे। नित्यं सुपाठाद पुनर्भवं च। इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये गोकर्णमोक्षवर्णनं नाम 5मोऽध्यायः।